श्रीभैरव उवाच शृणु देवी जगन्माता ज्वालादुर्गां ब्रवीम्यहम् कवचं मन्त्रगर्भं च त्रैलोक्यविजयाभिधम् अप्रकाश्यं परं गुह्यं न कस्य कथितं मया विना मुना न सिद्धिः स्यात् कवचेन महेश्वरी अवक्तव्यमदातव्यं दुष्टया साधकाय च निन्दकायान्यशिष्याय न वक्तव्यं कदाचन। श्रीदेव्युवाच त्रैलोक्यनाद वद मे बहुधा कथितं मया स्वयं त्वया प्रसादोऽयं कृतस्नेहेन मे प्रभो। श्रीभैरव उवाच प्रभाते चैव मध्याह्ने सायंकालेऽर्धरात्रके कवचं मन्त्रगर्भं च पठनीयं परात्परम् मधुना मत्समांसादि मोदकेन समर्चयेत् देवतां परया भक्त्या पठेत् कवचमुत्तमम्। ॐ ह्रीं मे पातु मूर्धानं ज्वालद्वक्षरमातृका ॐ ह्रीं श्रीमेवतात् फालं त्र्यक्षरी विश्वमातृका ॐ ऐं क्लीं सौः मम व्यात् सा देवी माया भ्रुवो मम ॐ अं आं इं ईं हुस्सौ पायन्नेत्रा मे विश्वसुन्दरी ॐ ह्रीं ह्रीं सौः पुत्रनासां ॐ कर्णौ च मोहिनी कं क्रूं लं लूं सौः मे बालापायद्गण्डौ च चक्षुषी ॐ ऐं ॐ औं सदा व्यान्ने मुखं श्रीभगरूपिणी अं ॐ ह्रीं क्लीं सौः प्रायद्गलं मे भगधारिणी कं खं गं घं हौः स्कन्दौ मे त्रिपुरेश्वरी डं चं छं जं सौं वक्षपायाच्च बैन्दवेश्वरी भ्रूं ञं टं ठं सौं ऐं क्लीं हूं ममाव्यात्सा भुजान्तरम् डं डं णं तं स्तने पायाद्भेरुण्डा मम सर्वदा यं दं धं नं कुक्षिं पायान्महिरीं श्रीं पराजया पं फं बं श्रीं ह्रीं सौः पार्श्वं मृडानी पातु मे सदा भं मं यं रं श्रीं सौं लं मं नाभिं मे पातु कन्यका शं शं सं हं सदा पातु गुह्यं मे गुह्यकेश्वरी वृक्षः पातु सदा लिङ्गं ह्रीं श्रीं लिङ्गनिवासिनी ऐं क्लीं सौः पातु मे म्रेढं पृष्ठं मे पातु वारुणी ॐ श्रीं ह्रीं क्लीं हूं सौं पातु
ऊरू मे पात्वमा सदा। ॐ ऐं क्लीं सौः यां वात्याली जङ्घे पायात् सदा मम। ॐ श्रीं सौः क्लीं सदा पायाज्ञानुनीकुलसुन्दरी। ॐ श्रीं ह्रीं हुं कूवली च गुल्फो ऐं श्रीं मामवतु। ॐ श्रीं ह्रीं क्लीं ऐं सौः पायात् कुण्ठी क्लीं ह्रीं श्रौं मेतलम्। ॐ प्रीं श्रीं पादौ सौः पायाद् ह्रीं श्रीं क्रीं कुत्सिता मम। ॐ ह्रीं श्रीं कुटिला ह्रीं क्रीं पादपृष्ठं च मेवतु। ॐ श्रीं ह्रीं श्रीं च मे पातु पादस्था अङ्गुली सदा। ॐ ह्रीं सौं ऐं कुः मज्जां ॐ श्रीं कुन्ती मामवतु। रक्तं कुम्भेश्वरी ऐं क्लीं सुक्तं पायच्छ कूचरी। पातु मेऽङ्गानि सर्वाणि ॐ ह्रीं श्रीं क्लीं ऐं सौं सदा। पादादिमूर्धपर्यन्तं ह्रीं क्रीं श्रीं कारुणी सदा। मूर्धादिपादपर्यन्तं पातु क्लीं श्रीं कृतिमर्मा। ऊर्ध्वं मे पातु ब्रां ब्राहिम् अधं श्रीं शाम्भवी मम। दुं दुर्गा पातु मे पूर्वे वां वाराही शिवालये। ह्रीं क्रीं हूं श्रीं च मां पातु उत्तरे कुलकामिनी। नारसिंही सौं ऐं क्लीं वायव्ये पातु मां सदा। ॐ श्रीं क्रीं ऐं च कौमारी पश्चिमे पातु मा सदा। ॐ ह्रीं श्रीं निवृतौ पातु मातङ्गी मां शुभङ्करी। ॐ श्रीं ह्रीं क्लीं सदा पातु दक्षिणे भद्रकालिका। ॐ श्रीं ऐं क्लीं सदाग्नेया मुग्रतारा तदावतु। ॐ वं दशदिशो रक्षेन्मां ह्रीं दक्षिणकालिका। सर्वकालं सदा पातु ऐं सौः त्रिपुरसुन्दरी। मारीभये च दुर्भिक्षे पीडायां योगिनी भये। ॐ ह्रीं श्रीं त्यक्षरी पातु देवी ज्वालामुखी मम। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। त्रैलोक्यविजयं नाम मन्त्रगर्भं महेश्वरी। अस्य प्रसादादिसोऽहं भैरवाणं जगत्त्रये। सृष्टिकर्तापहर्ता च पठनादस्य पार्वती। कुङ्कुमेन लिखेद्भुर्जे असवेन स्वरेतसा। स्तम्भयेदखिलान् देवान्
मोहयेदखिला प्रजा मारयेदखिलान् शत्रून् वसयेदपि देवता बाहौ धृत्वा चरेद्युद्धें शत्रून् जित्वां गृहं व्रजेत् पोते रणे विवादे च कारायां रोगपीडने ग्रहपीडादिकालेषु पठेत् सर्वं शमं व्रजेत् इतीदं कवचं देवी मन्त्रगर्भं सुरार्चितं यस्य कस्य न दातव्यं विना शिष्याय पार्वती मासेनैकेन भवेत् सिद्धिर्देवानां या च दुर्लभा पठेन्मासत्रयं मर्त्यो देवी दर्शनमाप्नुयात् श्रीभैरव उवाच शृणु देवी जगन्माता ज्वाला दुर्गां ब्रवीम्यहम् कवचं मन्त्रगर्भं च त्रैलोक्यविजयाभिधम् अप्रकाश्यं परं गुह्यं न कस्य कथितं मया विना मुना न सिद्धिः स्यात् कवचेन महेश्वरी अवक्तव्यमदातव्यं दुष्टया साधकाय च निन्दकायान्यशिष्याय न वक्तव्यं कदाचन श्रीदेव्युवाच त्रैलोक्यनाद वद मे बहुधा कथितं मया स्वयं त्वया प्रसादोऽयं कृतस्नेहेन मे प्रभो श्रीभैरव उवाच प्रभाते चैव मध्याह्ने सायङ्कालेऽर्धरात्रके कवचं मन्त्रगर्भं च पठनीयं परात्परम् मधुना मत्समांसादि मोदकेन समर्चयेत् देवतां परया भक्त्या पठेत् कवचमुत्तमम् ॐ ह्रीं मे पातु मूर्धानं ज्वालद्वक्षरमातृका ॐ ह्रीं श्रीमेवतात् फालं त्र्यक्षरी विश्वमातृका ॐ ऐं क्लीं सौः मम व्यात् सा देवी माया भ्रुवो मम ॐ अं आं इं ह्रीं हुस्सौ पायन्नेत्रा मे विश्वसुन्दरी ॐ ह्रीं ह्रीं सौः पुत्रनासां ॐ कर्णौ च मोहिनी कं क्रूं लं लूं सौः मे बालापायद्गण्डौ च चक्षुषी ॐ ऐं ॐ औं सदा व्यान्ने मुखं श्रीभगरूपिणी अं ॐ ह्रीं क्लीं सौः प्रायद्गलं मे भगधारिणी कं खं गं घं हौः स्कन्दौ मे त्रिपुरेश्वरी डं चं छं जं सौं वक्षपायाच्च बैन्दवेश्वरी भ्रूं ञं टं ठं सौं ऐं क्लीं हूं ममाव्यात्सा भुजान्तरम् डं डं णं तं स्तने पायाद्भेरुण्डा मम सर्वदा यं दं धं नं कुक्षिं
पायान्मम ह्रीं श्रीं पराजया पं फं बं श्रीं ह्रीं सौः पार्श्वं मृडानी पातु मे सदा भं मं यं रं श्रीं सौं लं मं नाभिं मे पातु कन्यका शं शं सं हं सदा पातु गुह्यं मे गुह्यकेश्वरी वृक्षः पातु सदा लिङ्गं ह्रीं श्रीं लिङ्गनिवासिनी ऐं क्लीं सौः पातु मे म्रेढं पृष्ठं मे पातु वारुणी ॐ श्रीं ह्रीं क्लीं हूं सौं पातु ऊरू मे पात्वमा सदा ॐ ऐं क्लीं सौः यां वात्याली जङ्घे पायात् सदा मम ॐ श्रीं सौः क्लीं सदा पायाज्ञानुनीकुलसुन्दरी ॐ श्रीं ह्रीं हुं कूवली च गुल्फो ऐं श्रीं मामवतु ॐ श्रीं ह्रीं क्लीं ऐं सौः पायात् कुण्ठी क्लीं ह्रीं श्रौं मे तलम् ॐ प्रीं श्रीं पादौ सौः पायात् ह्रीं श्रीं क्रीं कुत्सिता मम ॐ ह्रीं श्रीं कुटिला ह्रीं क्रीं पादपृष्ठं च मेवतु ॐ श्रीं ह्रीं श्रीं च मे पातु पादस्था अङ्गुली सदा ॐ ह्रीं सौं ऐं कुः मज्जां ॐ श्रीं कुन्ती मामवतु रक्तं कुम्भेश्वरी ऐं क्लीं सुक्तं पायच्छ कूचरी पातु मेऽङ्गानि सर्वाणि ॐ ह्रीं श्रीं क्लीं ऐं सौं सदा पादादिमूर्धपर्यन्तं ह्रीं क्रीं श्रीं कारुणी सदा मूर्धादिपादपर्यन्तं पातु क्लीं श्रीं कृतिमर्मा ऊर्ध्वं मे पातु ब्रां ब्राहिम् अधं श्रीं शाम्भवी मम दुं दुर्गा पातु मे पूर्वे वां वाराही शिवालये ह्रीं क्रीं हूं श्रीं च मां पातु उत्तरे कुलकामिनी नारसिंही सौं ऐं क्लीं वायव्ये पातु मां सदा ॐ श्रीं क्रीं ऐं च कौमारी पश्चिमे पातु मा सदा ॐ ह्रीं श्रीं निवृतौ पातु मातङ्गी मां शुभङ्करी ॐ श्रीं ह्रीं क्लीं सदा पातु दक्षिणे भद्रकालिका ॐ श्रीं ऐं क्लीं सदाग्नेया मुग्रतारा तदावतु ॐ वं दशदिशो रक्षेन्मां ह्रीं दक्षिणकालिका सर्वकालं सदा पातु
ऐं सौः त्रिपुरसुन्दरी मारीभये च दुर्भिक्षे पीडायां योगिनी भये ॐ ह्रीं श्रीं त्यक्षरी पातु देवी ज्वालामुखी मम इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं त्रैलोक्यविजयं नाम मन्त्रगर्भं महेश्वरी अस्य प्रसादादिसोऽहं भैरवाणं जगत्त्रये सृष्टिकर्तापहर्ता च पठनादस्य पार्वती कुङ्कुमेन लिखेद्भुर्जे असवेन स्वरेतसा स्तम्भयेदखिलान् देवान् मोहयेदखिला प्रजा मारयेदखिलान् शत्रून् वसयेदपि देवता बाहौ धृत्वा चरेद्युद्धें शत्रून् जित्वां गृहं व्रजेत् पोते रणे विवादे च कारायां रोगपीडने ग्रहपीडादिकालेषु पठेत् सर्वं शमं व्रजेत् इतीदं कवचं देवी मन्त्रगर्भं सुरार्चितं यस्य कस्य न दातव्यं विना शिष्याय पार्वती मासेनैकेन भवेत् सिद्धिर्देवानां या च दुर्लभा पठेन्मासत्रयं मर्त्यो देवी दर्शनमाप्नुयात् इति श्रीरुद्रयामलतन्त्रे श्रीभैरवदेवी संवादे श्रीदीपदुर्गाकवचस्तोत्रं सम्पूर्णम्।